चन्द्रो जलमर्कोऽग्निः मृद्भूः छायापि या तमस्तद्धि छादयति शशिसूर्यं शशिनं महती च भूच्छाया। पदच्छेदः चन्द्रो जलमर्कोऽग्निः चन्द्रः अधिकं जलम् अधिकम् अर्कः अधिकम् अग्निः। मृद्भूः मृत् अधिकं भूः। छायापि छाया अधिकम् अपि। तमस्तद्धि तमः अधिकं तत् अधिकं हि। अन्वयः अन्वयार्थः चन्द्रः शशी जलं जलमयः अर्कः सूर्यः अग्निः अग्निमयः भूः भूमिः मृत् मृण्मयी या छाया रूपीकृता छाया अपि च। तत् तमः तत् अन्धकारं हि अस्ति एव। शशी चन्द्रः सूर्यम् आदित्यं छादयति आच्छादयति तत् सूर्यग्रहणं तत् सूर्यग्रहणमिति अभिधीयते। महती विशाला भूच्छाया भूम्याः छाया शशिनं चन्द्रं छादयति आच्छादयति तत् चन्द्रग्रहणं तत् चन्द्रग्रहणम् इति अभिधीयते। अन्वयः चन्द्रः जलम् अर्कः अग्निः भूः मृत् या छाया अपि तत् तमः हि। शशी सूर्यं छादयति तत् सूर्यग्रहणं। महती भूच्छाया शशिनं छादयति तत् चन्द्रग्रहणम्। आशयः चन्द्रः जलमयः अस्ति सूर्यः अग्निमयः अस्ति भूमिः मृण्मयी भवति। यदा चन्द्रः सूर्यम् आच्छादयति तदा भूमेः केषुचित् प्रदेशेषु चन्द्रस्य छाया व्याप्नोति। तेषु प्रदेशेषु अन्धकारः दृश्यते तत् सूर्यग्रहणम्। यदा भूमेः महती छाया चन्द्रं छादयति तदा चन्द्रे अन्धकारं व्याप्नोति तत् चन्द्रग्रहणम्। एते द्वे अवस्थे सूर्यः भूमिः चन्द्रः च ऋजुरेखावस्थितेषु एव सम्भवतः।